ओम इंद्रश्रेष्ठानि द्रविणानि देहि चित्तिं दक्षस्व सुभगत्वमस्वे पोषं रयेनामरिष्टिं तनूनां स्वाद्मानं वाचः स्वदिन्नत्वमन्नां स्वाहा। ओम स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसाविव पुनर्ददताग्नता जानता संगमे महे स्वाहा। ओम आनो भद्राः क्रतवो यन्तु विश्वदो दब्धासु अपरितास उद्भिदाः देवानो यथा सद्मिद्वृद्धे असन्नप्रायवो रक्षितारो दिवे दिवे। ओम देवानां भद्रासु मतेरिजो यतां देवानां रातिरभिनो निवर्ततां देवानां सख्यमुपसेदिमा वयं देवान आयो प्रतिरन्तु जेवसे। ओम स्वस्ति नः इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्ट